ईश्वर परमकृष्ण सच्चिदानन्दविग्रह। अनादिरादिर्गोविन्द सर्वकारणकारणम्। चिन्तामणिप्रकरसद्मसुकल्पवृक्ष। लक्षावृतेषु सुरभेरभिपालयन्तम्। लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानम्। गोविन्दमादिपुरुषं तमहं भजामि। वेणुं कोणन्तमरविन्ददलायताक्षं। बर्हार्वतं समसिताम्बुदसुन्दराङ्गम्। कन्दर्पकोटिकमनीयविशेषशोभम्। गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलसद्वनमाल्यवंशी। रत्नाङ्गदं प्रणयकेलिकलाविलासम्। श्यामं त्रिभङ्गललितं नियतप्रकाशं। गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ते। पश्यन्ति पान्ति कलय।